श्रीगणेशाष्टकं श्रीगणेशाय नमः अथ श्रीगणेशाष्टकम् अजं निर्मलं निर्गुणं ज्ञानरूपं निराकारसंसारसारं परेशं जगद्मङ्गलं विश्ववन्द्यं पवित्रं प्रभु सिद्धितं गणेशं नमामि प्रसन्नं सदा ब्रह्मरूपं तुरीयं सदैकाश्रयं प्राणिनामेकमात्रं परं नित्यमानन्दकानन्दनीरं प्रभुसिद्धिदन्तं गणेशं नमामि गुरुं ज्ञानिनां योगिनां तत्त्वरूपं तथा प्राणिनां विघ्ननाशं गणेशम् सदा मङ्गलं पार्वतीपुत्रमेकं प्रभुं सिद्धिदन्तं गणेशं नमामि सदुर्वादुलं कुङ्कुमं रक्तपुष्पं तथा चन्दनं सुन्दरं रक्तवस्त्रं सदाधारकं ज्ञानमूर्तिं कण्डं प्रभुसिद्धिदन्तं गणेशं नमामि सुसौम्यं निजं निर्विकल्पं वरेण्यं सुज्ञानं सुखं सत्स्वरूपं सुगम्यं सुं मुनीशं महेशस्य पुत्रं प्रभूतं सिद्धितं गणेशं नमामि सदा ध्यायमाना गणेशस्य देवः तथा प्रार्थयन्तश्च वेदा गणेशम् गणेशाश्रये सन्ति जीवा जीवासमस्ता प्रभुसिद्धिदन्तं गणेशं नमामि प्रभुधर्मकामार्थमोक्षप्रदन्तं पुनः पुत्रदं ज्ञानदं सर्वदं च तथा साधकं सर्वकामप्रदश्चं सर्वकामप्रदश्च प्रभुसिद्धिदन्तं गणेशं नमामि अहं त्वां सदा प्रार्थये भो गणेश प्रसन्नो भवन सर्वदा बुद्धिनाथ परं दर्शनं मां ददातु यनन्तं प्रभुसिद्धिन्तं गणेशं नमामि प्रातःकाले शुचिर्भूत्वाय पठन्ति नरा सदा श्रीगणेशाष्टकं स्तोत्रं सुखदं मोक्षदं भवेत् इति श्री ब्रह्मचारिविरचितं श्रीगणेशाष्टकं श्री श्रीस्वामी समर्थ